स्त्रीणाञ्जलीनां पुरुषाञ्जलीनां क्षीराब्धिकन्यां कलुप्रोक्षणीनां सुवर्णपात्रे यदि शुभ्रदण्डुले स्मरे स्मरैस्तान शुभैश्च मङ्गलम् स्त्रीणाञ्जलीनां पुरुषाञ्जलीनां क्षीराब्धिकन्यां कलुप्रोक्षणीनां सुवर्णपात्रे यदि शुभ्रदण्डुले स्मरै स्मरैस्तान शुभैश्च मङ्गलम् हिरण्यवर्णां हरिणीं सुवर्णरजतां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयं जामश्वं पुरुषाणः अश्वपूर्वामृतमध्यां मस्तिनाथप्रबोधिनीं श्रियं देवीमुपपये श्रीर्महादेवीर्जुषतां तांसोऽस्मितां हिरण्यप्राकार मार्द्राञ्जुलन्तीं दृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिवपप्पये श्रियं चन्द्रां प्रभासां नशसाज्ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्याः लक्ष्मेः उभयतु मां देवसखकीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तमर्ध्यं ददातु मे क्षुद्विवासामलाङ्गेश्चामलक्ष्मीर्नाशयाम्यः अभूतमसमर्थिं च सर्वान्निर्णुदमे गृहात् गन्धद्वारान्तरादृशान् नित्यपुष्टाङ्करेषणीम् ईश्वरेकं सर्वभूतानान्तामिवपप्पये श्रियम् श्रेर्मे भजतो अलक्ष्मीर्मे नश्यतो मनसक्काममागोतिं वासत्सत्यमशीमहे पशूनागं रूपमन्नस्या मयि श्रीश्रेतां निजः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धाने चिक्लीतमिषमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यत्करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां आवह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योष्वान् विन्देयं पुरुषाणः यस्य च प्रयतो भूत्वा जुहुयादाज्यमन्वहम् श्रियःपञ्चदशर्थिं च श्रीकामस्य सतं जपेत् आनन्दकर्तमस्यैव चिक्लेत इति विश्रुताः ऋषयस्ते त्रयः पुत्रा स्वयं श्रीदेवी देवता पद्मासने पद्मभूरो पद्माक्षे पद्मसम्भवे त्वं मां भजस्व पद्माक्षे येन सौख्यं लभाम्यः अश्वदायी च गोदायी धनदायी महाजने धनं मे द्विषदां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यमस्तिष्वाजा विगोरदं प्रजानां भवति माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमेषानां सूर्याभां श्रियमेश्वरीं चन्द्रसूर्याग्निः सर्वाभां महालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेजसो मं पिबसो मं पिबतु वृत्रः सोमन्दनस्य सोमिनो मह्यं ददातु सोमिने न क्रोधो न समात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रेयोक्तं जपे सदा वर्षन्तु देवि भामर्दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्दिशोजहे पद्मप्रिये पद्मनि पद्महस्ते पद्मालये पद्मजलायुताक्षे विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं महिसन्निधस्वा व्यासा पद्मासनस्था विपुलकटतटे पद्मपत्रायुताक्षे गम्भीरावर्तनाभिस्तनवर्णमिदां शुभ्रवस्त्रोत्तरीयां लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिघनकथितैः स्नापिता हिमकुम्भैः नित्यं सा पद्महस्ता मम वसति गृहे सर्वमाङ्गल्ययुक्ताम्
लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वते श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा पराङ्कुशोपाशमवैधमुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटे प्रतिमां त्रिनेत्रां भजेहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवे नारायणे नमोऽस्तुते।